तेजस्विनावधीतमस्तु मा सूरयः यो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कः श्लोकः? यदि प्रयास्यत्यतपारमेष्ट्यं वैहासानाम् उत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेत् मनसा इन्द्रियैश्च योगेश्वराणां गतिम् आमनन्ति बहिः त्रिलोक्याः पवनान्तरात्मा न कर्मभिः गतिम् आप्नुवन्ति विद्या तपो योग समाधिभाजाम्। एवं वा तद्वा? कः श्लोकः? अहं न जानामि। इदानीं तदेव वदामि। अस्तु। श्लोकस्य ओके। संख्या कः? का? द्वितीयस्कन्धे द्वितीयः अध्यायः। द्वितीयस्कन्धे द्वितीयः अध्यायः। वैश्वानरं याति विहाय सा गतः सुषुम्मुनया ब्रह्मपतेन शोचिषा विदूतकल्कः अथ हरेः उदस्तात् प्रयाति चक्रं नृपशैंशुमारम् इति वर्तते। एषः श्लोकः अभूत् कः? हरि वैश्वानरं ओम्। याति अभूत् अभूत् अवश्यम् अग्रे। एवं चेत् तद्विहाय तत्किञ्च अनन्तरं वैश्वानरं नाम कः इति उक्तम्। योऽन्तः पचति भूतानां यस्तपत्यण्डमध्यगः सोऽग्निर्वैश्वानरो मार्गो देवानां पितॄणां मुनेः इति उक्तम्। एतदपि उक्तं स्यात्। पुनः वदामि। वैश्वानरं याति इति योगिनः मार्गम् आह वैश्वानरं सुषुम्ना नाड्या उत्क्रम्य हृदयाकाशेन सुषुम्नाख्येन शोचिषा गतः अर्चिरादिदेवान् गत्वा अथ वैश्वानरं याति योगी इति उक्तम्। योगी कथं गच्छति? मोक्षं कथं गच्छति इति मार्गः इदानीम् उच्यते। अर्चिरादिपथा वायुं प्राप्यते न जनार्दनं यान्त्युत्तमानरोच्चाद्य ब्रह्मलोकात् सह मुना इति ब्रह्मसूत्रे 4th अध्याये तत्र अर्चिरादि मार्गः उक्तः तदेव अत्र उच्यते। अतः वैश्वानरं याति इति उक्तम्। अर्चिरादिदेवान् गत्वा, अर्चिरादिः इति देवानां नाम, तत् अर्चिरादिदेवान् गत्वा अथ वैश्वानरं याति। अनन्तरं वैश्वानरं प्राप्य विदूतकल्कः अर्थात् दग्धपापतृणः ततः वैश्वानरलोकात् उपरि हरेः शैंशुमारचक्रं वर्तते। शिंशुमारस्वरूपं चक्रं वर्तते तद्याति इति उक्तं। प्रयाति इति एतावदुक्तं। वैश्वानरे द्युनद्यां वा सूर्ये वा देह एव वा विधूय सर्वपापानि यान्ति किं स्तुघ्नकेशवम् इति उक्तम्। इदानीं वैश्वानरं याति इति उक्तं। कः सः वैश्वानरः इति चेत् योऽन्तः पचति भूतानां यस्तपत्यण्डमध्यगः सोऽग्निर्वैश्वानरो मार्गो देवानां पितॄणां मुनेः तदेव उच्यते। यो भूतानाम् अन्तः कोष्ठक अग्नौ स्थित्वा तद्भुक्तं चतुर्विधम् अन्नं पचति। तद्दिनेपि एतदुक्तं मया। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इति कृष्णः भगवद्गीतायाम् उक्तवान्। स एव वैश्वानरः अग्निः नाम। अन्यः लौकिकाग्निः न, स एव वैश्वानरः इति उच्यते। कः सः किं करोति? भूतानाम् अन्तः कोष्ठक अग्नौ स्थित्वा सः
जीवः जीवः यद्यद् भुङ्क्ते तत्सर्वं चतुर्विधम् अन्नं सः पचति। एवं यश्च ब्रह्माण्डमध्यगः स्वपुरमध्यगः तपति प्रकाशते। एवञ्च ब्रह्माण्डस्य मध्यभागे स्थित्वा स एव वैश्वानरः प्रकाशं करोति। सः प्रकाशते तपति। सः प्रधानवह्निः वैश्वानराख्यः ब्रह्मदेव पितृलोकगन्तुः मुनेः योगिनः कर्मयोगिनश्च गम्यत्वात् मार्गः इति ईरितः। ब्रह्मदेव पितृलोकगन्तुः मुनेः ब्रह्मदेवलोकं ये गच्छन्ति पितृलोकं ये गच्छन्ति तेषां पुनः योगिनः कर्मयोगिनश्च गम्यत्वात्। एवञ्च योगिनां कर्मयोगिनां मार्गः अर्चिरादिः इति उच्यते। पितृयानं देवयानं ब्रह्मयानम् इति त्रिधा गच्छन् वैश्वानरं याति तस्मान्मार्गः स ईरिता इति उक्तम्। तदेव उच्यते। किमुच्यते? पितृयानं देवयानं ब्रह्मयानम् इति त्रिधा इति मार्गत्रयं वर्तते। एकं पितृयानम् अनन्तरं देवयानं पुनः ब्रह्मयानम् इति। एवञ्च त्रिधा गच्छन् मार्गत्रयं स्वीकृत्य गच्छति कश्चन जीवः मुनिः योगी गच्छन् वैश्वानरं याति वैश्वानरलोकं प्रति गच्छति। अतः अर्चिरादिः कश्चन मार्गः इति वर्णितः। तस्मान् मार्गः इति सः इतीरितः इति उक्तम्। हरे नमः। एकस्मिन् निमेषे। एतदुक्तं वैश्वानर इति जाठराग्नेः प्रसिद्धं नामधेयम् इति उक्तम्। एवञ्च ज्ञानी किं करोति? वैश्वानरं सः प्रयास्यति इति उक्तं। तत् कः सः वैश्वानरः इत्युक्तम्। अतः पितृयानं देवयानं ब्रह्मयानम् इति त्रिधा गच्छन् वैश्वानरं याति तस्मान्मार्गः स ईरिता इति उक्तम्। वैश्वानरः विशेषतः मार्गदेवता इति उक्तम्। पितृयानं देवयानं ब्रह्मयानम् इति मार्गत्रयं वर्तते। एवञ्च त्रिभिः मार्गैः
देहात् उत्क्रम्य सः योगी गच्छति। परन्तु नाड्यः पुनः अन्याः भवन्ति इति उक्तम्। देवयानं पितृयानं पितृयानं देवयानं ब्रह्मयानम् इति उक्तं किल। तत्र एवं देवयानं पितृयानं ब्रह्मयानम् इत्यस्य अर्थः कः इति चेत् के इदानीं देवयानमार्गात् मार्गं स्वीकृत्य के गच्छन्ति इदानीम् इति चेत् अस्माकं देहे दक्षिणपार्श्वे पिङ्गला इति नाडी वर्तते। एवं पिङ्गलनाड्या ये उत्क्रमन्ति जीवाः ते पुनः अहः इति देवयानमार्गः वर्तते। एवञ्च पिङ्गलनाडीद्वारा यदि जीवः सुषुम्नानाडीं प्राप्य अनन्तरं यदि बहिर्गच्छति प्राणत्यागं करोति तर्हि सः पुनः पुरुषः सः जीवः सः देवयानमार्गेण गच्छति इति उक्तम्। एवमेव अस्माकं सुषुम्नायाः सुषुम्नानाडी मध्ये वर्तते। सुषुम्नायाः वामपार्श्वे पुनः इडा इति नाडी वर्तते। इडानाड्या ये उत्क्रमन्ति ते पुनः रात्रि इति पितृमार्गस्य नामधेयं वर्तते। एवञ्च पितृयानमार्गः इति कश्चन वर्तते, तस्य रात्रिमार्गः इत्यपि उच्यते। तादृशमार्गेण गच्छन्ति। पुनः केचन पुनः साक्षात् इडाम् अथवा पिङ्गलां विहाय साक्षात् जीवः सुषुम्ना इति या मध्ये नाडी वर्तते तया नाड्या यदि जीवः उत्क्रमति उपरि गच्छति अनन्तरं बहिर्गच्छति तर्हि ब्रह्मनाड्या सह उत्क्रान्तः इत्यर्थः। एवञ्च तस्य ब्रह्मयानम् इति उच्यते। तस्यैव विष्णुवत्ता इति उच्यते। विष्णुवत्ता नामकं नामिका सा ब्रह्मनाडी। ब्रह्मयानं विष्णुना वत्ता नामकं ब्रह्मयानं ते गच्छन्ति इति उच्यते। तत् भागवततन्त्रे एतत् सर्वम् उक्तं। दक्षिणाः पिङ्गला सर्वाः इडा वामाः प्रकीर्तिताः। सुषुम्नायाः दक्षिणभागे याः नाड्यः वर्तन्ते ताः नाड्यः पिङ्गलाः इत्युच्यन्ते। वामाः नाड्यः इडाः इति प्रकीर्त्यन्ते। नाड्यो अथ मध्यमाः प्रोक्ताः सुषुम्ना वेदपारगैः इति भागवतन्त्रे उक्तम्। देवयानस्य मार्गस्थाः अहशब्दाभिसंज्ञिताः। अहशब्देन अह इति तस्य नामधेयं। देवयानमार्गे देवताः भवन्ति। देवतानां नामधेयं किम्? देवतानां नामधेयम् अहः इति। एवञ्च अहः इति देवतानां नामधेयम्। एवञ्च अत एव देवयानम् इति उच्यते। यतः तत्र देवताः भवन्ति। अहः इति नामिकाः देवताः तत्र भवन्ति। पितृयानमार्गे पुनः देवताः भवन्ति। तासां देवतानां नामधेयं वर्तते रात्रिः इति। अतः अहः इत्यस्य डे टैम्, रात्रि इत्यस्य नैट् टैम् इत्युच्यते अस्माभिः।
परन्तु अहः इति देवतानां नामधेयं, रात्रि इति देवतानां नामधेयम्। एवञ्च पितृयानमार्गे रात्रिनामिकाः देवताः भवन्ति इति बृहत्तन्त्रे उक्तम्। देवयानस्य मार्गस्थाः अहशब्दापि संहिताः, पितृयानस्य मार्गस्थाः रात्रिशब्दाह्वयामताः इति आचार्यैः भागवततात्पर्ये बृहत्तन्त्रवाक्यम् उद्धृत्य एतदुक्तम्। अनन्तरं शतायुर्मरणं चैव कालिकं परमावृतिः इत्यभिधाने तदुच्यते। शतायुः कालिकपर आवृत्ति शब्दैः मरणमेव उच्यते इति अभिधानग्रन्थे उक्तम्। अतः शतवर्षानन्तरं यदि मरणम् आगच्छति किल, अतः शतायुः इति मरणस्य नामधेयम्। एवं कालयमस्य कालः इति नामधेयं वर्तते। एवञ्च कालयमेन अस्माकं मरणम् आगच्छति किल, अतः तस्य कालिक इत्यपि नामधेयं भवति। एवं पर इति ब्रह्मणः यदायुष्यं वर्तते तदन्ते पुनः सर्वेषां मरणम् आगच्छति इति दृष्ट्या पर इति मरणम् उच्यते। एवञ्च एतादृशमरणकाले ज्ञानादीनाम् आवरणं यद्वर्तते, अतः आवृतिः इति मरणस्य नामधेयं भवति। अर्थात् मरणकाले सम्प्राप्ते अस्माकं ज्ञानं नष्टं भवति, तत्र किञ्चित् आवरणम् आगच्छति, अतः मरणस्यैव आवृतिः इति उच्यते। एवञ्च शतायुः मरणं चैव कालिकं परम् आवृतिः इति मरणस्यैव नामधेयानि भवन्ति इति अभिधानग्रन्थे उक्तम्। पुनः एतत् सर्वं कुत्र उक्तम्? देवयानं पिङ्गलाभिः अहान्नीति शतायुषा रात्रिः इडाभिः पितॄणां विषुवत्तां सुषुम्नया इति भागवते एव तत्र 27तमे श्लोके तदुक्तम्। अतः अत्र शतायुषा इति वर्तते। शतायुषा इत्यस्य शतम् आयुः भवति, अनन्तरं मरणं गच्छत्येव। एवञ्च यदि कस्यचित् पुरुषस्य शतम् आयुः भवति, तदनन्तरमपि यदि सः जीवति, तर्हि कथं वा देवयानं वा पितृयानं वा सः गन्तुमर्हति इति प्रश्नः भवति। अतः अत्र शतायुषा इत्यस्य शतायुषा इति पदं किमुच्यते? मरणानन्तरम् इत्येव उच्यते इति। अतः शतायुः मरणं चैव कालिकं परम् आवृतिः इत्यादि शब्दाः मरणमेव उच्यन्ते इति अस्माभिः अत्र उक्तम्। पिङ्गलाभिः शतायुषा अहस्संगं देवयानं येति इति स्पष्टमुक्तं। पिङ्गलाभिः देवयानं, पिङ्गलाभिः शतायुषा। अन्वयः कथं? श्लोके पिङ्गलाभिः शतायुषा अहस्संगं देवयानं येति, इडाभिः रात्रिसंगं पितृयानं येति, विषुवत्ता ब्रह्मयानः विशेषेण सुखं यतः इति उक्तम्। अर्थात् पिङ्गलानाडी इति या नाडी वर्तते, पिङ्गलनाड्या यदि जीवः उत्क्रमति,
अर्थात मरणं गच्छति, उत्क्रमति, मरणानन्तरं जीवः बहिः उत्क्रमति, सः अहः इति याः देवताः वर्तन्ते, तासां देवतानां मार्गं प्राप्य उत्तरत्र गच्छति इत्यर्थः। एवमेव इडा इति नाड्यः, इडाः इति नाड्यः वर्तन्ते। तासु नाडीषु अथवा तेभ्यः ताभ्यः नाडीभ्यः यदि जीवः उत्क्रमति तर्हि रात्रि इति नामधेयाः देवताः उपलभ्यन्ते, तदेव पितृयानम् इति उच्यते। तेषां जीवानां पितृयानम् उपलभ्यते इत्यर्थः। अनन्तरं ब्रह्मयानम् इति उक्तं किल इति चेत्, ब्रह्मयानम् इति कुतः उक्तं? विशेषरूपेण सुखं भवति इति दृष्ट्या ब्रह्मयानमार्गस्य विषुवत्ता इति उच्यते। विषुवत्ता इति तदेव श्लोके उक्तं। रात्रिः इडाभिः पितॄणां विषुवत्तां सुषुम्नया इति उक्तं। सुषुम्नया गताः जीवाः विषुवत्ताम् अर्थात विशेषेण सुखं भवति। अतः ब्रह्मयानमार्गे गच्छन्तः जीवाः विषुवत्ता इति उच्यते। विशेषसुखं ते प्राप्नुवन्ति। पिङ्ग इति सुखस्य नामधेयम्। एवञ्च पिङ्ग इति नामधेयं सुखं तत्र उपलभ्यते इति दृष्ट्या देवयानमार्गस्य पिङ्गला इत्यपि अर्थः भवति। एवञ्च अन्नं ददाति, अतः पितृयानमार्गस्य इडा इति उच्यते। एवं मार्गत्रयविषये पुराणेषु एवम् उक्तम्। विषुवत्ता, पिङ्गला, इडा इत्यादि शब्दैः एते मार्गाः तत्र पुराणेषु उक्ताः वर्तन्ते इति ब्रह्मतर्के उक्तम्। अनन्तरं तदुच्यते। तद्विश्वनाभिं त्वविपद्य विष्णोः अनीयसा विरजेन आत्मना एकं नमस्कृतं ब्रह्मविदाम् उपैति कल्पायुषो यद्विबुधाः रमन्ते। एतदुच्यते। इदानीं किमुच्यते? अधुना शिंशुमारलोकात् उपरितनमार्गप्रकारम् आह। शिंशुमारलोकः, शिंशुमारः इति विष्णोः एकं रूपं भवति। तादृशध्रुवलोकम् इति तदेव उच्यते। शिंशुमारलोकं प्राप्य अनन्तरम् उपरितनमार्गः कः इति चेत् इदानीम् उच्यते। तद्विश्वनाम् अनन्तरं महः इति लोकः वर्तते। भूः, भुवः, स्वहः, महः। महः इति लोकः वर्तते। एवञ्च महर्लोकं प्रति गच्छन्ति इति ज्ञानिनः शिंशुमारलोकं प्रति शिंशुमारलोकं एत्या अनन्तरं तस्मात् महरादिलोकान् गच्छन्ति ज्ञानिनः इति उच्यते। तद्विश्वनाभिं त्वविपद्य विष्णोः अनीयसा विरजेन आत्मनैकं नमस्कृतं ब्रह्मविदाम् उपैति अल्पायुषो यद्विबुधा रमन्ति। समस्त जगतः आधारभूतः कः? भगवान् विष्णुः। एवञ्च स एव विष्णुः ब्रह्मादिदेवैः ज्ञानिभिः नमस्कृतो वर्तते। तादृश विष्णुः शिंशुमाररूपं स्वीकरोति। एवञ्च शिंशुमाररूपं स्वीकृतवान् वर्तते। अतः तादृश शिंशुमाररूपं भगवन्तं विष्णुं प्राप्य ज्ञानी
तत्र सर्वान् दोषान् विमुच्य सर्वान् दोषान् तत्र परिहृत्य तत्रैव सूक्ष्मरूपेण लिङ्गदेहेन सः महरादिलोकान् प्राप्नोति जीवः इति उच्यते। तत्र के वर्तन्ते? कल्पपर्यन्तम् आयुः वर्तते देवतानाम्, एवञ्च देवताः महरादिलोकेषु विहारं कुर्वन्ति। एवञ्च यस्मिन् महरादिलोके कल्पायुपर्यन्तं जीवनं वर्तते येषां देवानां तेषां देवानां विहारस्थानं भवति महरादिलोकः। तान् लोकान् प्राप्नुवन्ति एते जीवाः इति एवञ्च ब्रह्मज्ञानिनः एवं गच्छन्ति इति। एवञ्च अन्यत्र किमुक्तम्? अन्यव्याख्यानेषु किमुक्तम्? शिंशुमारं प्राप्नुवन्ति ज्ञानिनः इति उक्तम्। एवञ्च शिंशुमार इति ग्रहनक्षत्रादि धारकः कश्चन वर्तते इति केवलग्रहनक्षत्रादि धारकः कश्चन पुरुषः शिंशुमारः इति अन्यैः व्याख्यातं वर्तते। वीरराघव व्याख्यानेपि ज्ञानिनः सर्वे जनलोकं प्राप्नुवन्ति इति उक्तम्। अन्यान्यव्याख्यानेषु महर्लोकं गच्छन्ति इति उक्तम्। वस्तुतः ज्ञानिनः सर्वे एकमेव लोकं नैव प्राप्नुवन्ति। सर्वे ज्ञानिनः महर्लोकमेव प्राप्नुवन्ति इति नार्थः। किन्तु महः, जनः, तपः, सत्यम्, अनन्तरं वैकुण्ठः इति पञ्चलोकाः सन्ति। तान् लोकान् तारतम्यानुसारेण तेषां ज्ञानानुसारेण सिद्ध्यनुसारेण तेषां साधनानुसारेण ते ज्ञानिनः तान् लोकान् प्राप्नुवन्ति इति अस्माभिः ज्ञेयम्। एवञ्च पिङ्गला इति या नाडी वर्तते, पिङ्गलया नाड्या उत्क्रान्ताः ये ज्ञानिनः वर्तन्ते ते ज्ञानिनः महर्लोकं गच्छन्ति। तत्रैव अधमाः महर्लोकं गच्छन्ति। मध्यमाः पिङ्गला नाडी वर्तते, तया नाड्या एव उत्क्रान्ताः ज्ञानिनश्च, परन्तु ते मध्यमज्ञानिनः। मध्यमज्ञानिनः पुनः जनलोकं प्राप्नुवन्ति। पुनः पिङ्गलनाड्या एव उत्क्रान्ताः वर्तन्ते केचन ज्ञानिनः, परन्तु ते उत्तमाः, मध्यमाः, अधमाः इति। एवञ्च अधमज्ञानिनः पुनः महर्लोकं, मध्यमज्ञानिनः जनलोकम्, उत्तमज्ञानिनः तपोलोकं प्राप्नुवन्ति इत्यर्थः। एतेभ्यः ज्ञानिभ्यः अत्युत्तमाः ये वर्तन्ते ते पुनः साक्षात् सुषुम्ना नाड्या ब्रह्मनाड्या उत्क्रान्ताः सन्तः ते उत्तरत्र गच्छन्ति। तत्रापि सुषुम्ना नाड्या ये ज्ञानिनः बहिरागताः ते अत्यन्तम् उत्तमज्ञानिनः, परन्तु तत्रापि द्वैविध्यं वर्तते। प्रतीकालम्बनाः अप्रतीकालम्बनाः इति द्विविधज्ञानिनः वर्तन्ते। प्रतीकालम्बनाः पुनः सत्यलोकं गच्छन्ति। अप्रतीकालम्बनज्ञानिनः पुनः वैकुण्ठस्य यदमुक्तं स्थानं वर्तते तत्र गच्छन्ति इति। अतः एव एतदुक्तम्। अशेषजगदाधारः
शिंशुमारो हरिपरः अतः शिंशुमारः इति कश्चन देवः न किन्तु शिंशुमारः इति भगवतः विष्णोः नामधेयम् स एव शिंशुमारशब्देन उक्तः तदेव उच्यते अशेषजगदाधारः सर्वलोकस्य जगतः आधारभूतः कः साक्षात् विष्णुः एव तस्य विष्णोः नामधेयं वर्तते शिंशुमार इति एवञ्च शिंशुमारो हरिपरः सर्वे ब्रह्मविदः नत्वा तं यान्ति परमं पदम् उत्तरलोकान्या प्राप्नुवन्ति उत्तरोत्तर जनलोकं वा महर्लोकं वा तपोलोकं वा सत्यलोकं वा अमुक्तवैकुण्ठस्थानं वा ये गन्तुमिच्छन्ति ज्ञानिनः ते किं कुर्वन्ति प्रथमतः शिंशुमारलोकं गच्छन्ति तत्र शिंशुमाराख्यं विष्णुं नमस्कृत्य तस्य आशीर्वादम् अनुग्रहं स्वीकृत्य अनन्तरं तान् लोकान् ते गच्छन्ति अतः शिंशुमारः नाम न केवलं कश्चन देवः अथवा ग्रहस्य नामधेयं न किन्तु शिंशुमारः इति साक्षात् श्रीकृष्णस्य विष्णोः नामधेयम् इति उच्यते सर्वे ब्रह्मपुराणे एतदुक्तम् तद्विष्णोर्विश्वाधारं रूपं प्रतिपद्य यत्र कल्पायुषः तं महर्लोकम् उपैति अनंतर कल्पायुषपर्यन्तं ये ज्ञानिनः जीवन्ति ते पुनः महर्लोकम् उपैति इति उक्तम् मन्वन्तरायुषस्वर्ग्याः महर्लोके तु काल्पिकाः आब्रह्मणो जनाद्यास्तु महर्लोकेऽपि ये वराः इति ब्राह्मे ब्राह्मपुराणे एतदुक्तं किमुक्तं ब्राह्मपुराणे इति चेत् तत्र एवमुच्यते शिंशुमाररूपी भगवन्तं नमस्कृत्य कल्पायुषपर्यन्तं ये जीवन्ति देवाः तान् महरादिलोकान् ब्रह्मज्ञानिनः प्राप्नुवन्ति कल्पायुपर्यन्तं ये जीवन्ति किल देवाः तत्र तेषां लोकः नाम महरादिलोकः एव यतः ब्रह्मपुराणे एतदुक्तं स्वर्गलोके ज्ञानिनः वर्तन्ते वा न वा वर्तन्ते एवञ्च स्वर्गलोके विद्यमानानां देवानाम् आयुः परिमाणं कियत् आयुः परिमाणं कियत् कालपर्यन्तं ज्ञानिनः स्वर्गं गत्वा तिष्ठन्ति इति चेत् स्वर्गलोके स्थितानां देवानाम् एकमन्वन्तरपर्यन्तम् आयुः वर्तते एकमन्वन्तरपर्यन्तम् आयुः तेषां वर्तते स्वर्गलोके स्वर्गलोकस्थानां देवानाम् अनन्तरं महर्लोकः इति वर्तते एवञ्च महर्लोके ब्रह्मणः एकं दिनं यद्भवति एवञ्च कल्पः इत्युच्यते दिनकल्पकालपर्यन्तं देवाः तत्र आयुः प्राप्य तत्र तिष्ठन्ति अनन्तरं जनलोकः इति वर्तते जनलोके ये देवाः वर्तन्ते तेषां महाकल्पकालपर्यन्तं ते तिष्ठन्ति देवतानाम् आयुः प्रमाणं कियद्वर्तते इति चेत् ब्रह्मप्रलयपर्यन्तं तदेव महाकल्पकालः दिनकल्पः कालः न महाकल्पकालः इति उच्यते तावत्पर्यन्तम् आयुः तेषां देवानां वर्तते एवञ्च महर्लोके पुनः भृगुः इत्यादयः उत्तमाः महर्लोके भवन्ति परन्तु तेषां पुनः केचन पुनः ब्रह्मप्रलयपर्यन्तं
वर्तन्ते इत्यपि विशेषरूपेण उक्तम् तदेव उच्यते तद्विष्णोर्विश्वाधारं रूपं प्रतिपद्ये यत्र कल्पायुषः तं महर्लोकम् उपैति मन्वन्तरायुषः स्वर्ग्याः महर्लोके तु काल्पिकाः आब्रह्मणो जनाद्यास्तु महर्लोकेऽपि ये वराः महर्लोकेऽपि ये अत्यन्तम् उत्तमाः सन्ति ते पुनः ब्रह्मप्रलयपर्यन्तं तिष्ठन्ति इति उक्तम् अतः इति ब्राह्मपुराणे एतत् सर्वम् उक्तम् इति आचार्यैः भागवततात्पर्ये एतत् सर्वम् उक्तम् महरादिलोकान् प्राप्य ज्ञानिनः ब्रह्मकालपर्यन्तं स्थित्वा ब्रह्मप्रलयकाले पुत्रस्य मुखानलेन दन्दह्यमानं सनिरीक्ष्य विश्वम्